आरोग्यनासिद्धर्थं सर्वाभिष्टैहितान्तर्थं मनोरञ्चिरफलप्राप्त्यर्थम् आध्यात्मिक आरुडैविक आदिभौतिक तापत्रय निवारणार्थं दुःस्वप्न दुःस्वप्न दौर्मनस्य दुर्भिक्ष दुर्व्यसन बुद्धिमोहारि सूचन दृष्टादृष्टदुष्टारिष्टपरिहारद्वारा सर्वाभिष्टैः शान्त्यर्थं श्रीमद्महामार्यम्बिका कृपाकटाक्षदासिद्धर्थं शुभ एकारण स्थानफलप्राप्त्यर्थं इह जन्मनि पूर्वजन्मनि जन्म जन्मान्तरकृतानुष्ठान संचित आगामि दुष्टारिष्टपरिहारद्वारा सर्वाभिष्टैः शान्त्यर्थं जन्माभ्यासार जन्म प्रपद्भिः एतदुष्टपर्यन्तं क्रियमाणानां समस्तविदपापः सद्यः अपनोदनार्थं श्रीमद् बालाम्बिका समेत अमृतमृत्युञ्जयेश्वर प्रसादात् वेदोक्त दीर्घायुष्यविवृद्धर्थं बालकानां विद्यागुणपालङ्करा सिद्ध्यर्थं कन्यकानाम् उचितकाले मनोवृद्धानुसारिणि विवाहप्राप्त्यर्थम् अपुत्रीणां शीघ्रमेह श्रीपुत्रसन्तानप्राप्त्यर्थं सुमङ्गलीनां दीर्घसुमङ्गलित्वप्राप्त्यर्थं सर्वरोगनिवारणार्थम् आदित्यादि नवानां ग्रहाणाम् आनुकूल्यस्थानेषु स्थिताः तेषां ग्रहाणां शुभफलप्रदातत्वदा सिद्ध्यर्थम् इह जन्मनि पूर्वजन्मनि जन्म जन्मान्तरकृतानुष्ठान समस्तविधपापः सद्यः अपनोदनार्थं सर्वपीठापरिहारार्थं सर्वदोषनिवारणार्थं मनोरञ्चितफलप्राप्तिपूर्वकमनुष्ठीयमानं शीघ्रमेह नूतन आलय महाकुम्भ